नीलचक्षुर्विजिह्मश्रुतिजडरसनं निघ्नितघ्राणवृत्ति स्व्यापाराक्षमत्वपरिमुषितमनश्वासमात्रावशेषम् विस्रस्ताङ्गं पतित्वा स्वपदपहरतात् अश्रियं वोर्कजन्मा कालव्यालावलीढं जगदगदैवोत्थापयन् प्राक्प्रतापः निःशेषं नैशमम्भः प्रसभमपनुदन् अश्रुलेशानुकारि स्तोकस्तोकापनीतारुणरुचिरचिराद् अस्तदोषानुषङ्गः दाता दृष्टिं प्रसन्नां त्रिभुवननयनस्याशु युष्मद्विरुद्धम् वध्याद्ब्रध्नस्य सिद्धाञ्जनविधिरपरः प्राक्तनोर्चिः प्रचारः भूत्वा जम्भस्य भेत्तुः ककुभिपरिभवारम्भभूशुभ्रभानोः बिभ्राणा बभ्रुभावं प्रसभमभिनवां भोजजृम्भा प्रगल्भाम् भूषा भूयिष्ठशोभा त्रिभुवनभवनस्यास्य वैभाकरी प्राग् बिभ्रान्ता भ्राजमाना विभवतु विभवोद्भूतये सा विभावः संसक्तं सिक्तमूलादभिनवभुवनोद्यानकौतूहलिन्या यामिन्या कन्ययेवामृतकरकलशावर्जितेनामृतेन अर्कालोकः क्रियाद्वो मुदमुदयशिरश्चक्रवालालवालात् उद्यन्बालप्रवालप्रतिमरुचिरहः पादपप्राक्प्ररोहः भिन्नं भासारुणस्य क्वचिदभिनवया विद्रुमाणां त्विषेव त्वङ्गन्नक्षत्ररत्नद्युतिनिकरकरालान्तरालं क्वचिच्च नान्तर्निःशेषकृष्णश्रियमुदधिमिव ध्वान्तराशिं पिबन्स्तात् और्वः पूर्वोऽप्यपूर्वोऽग्निरिव भवदघप्लुष्टयेर्कावभासः गन्धर्वैर्गद्यपद्यव्यतिकरितवचो हृद्यमातोऽद्यवाद्यैः आद्यैर्यो नारदाद्यैर्मुनिभिरभिनुतो वेदवेद्यैर्विभिद्य आसाद्यापद्यतेयं पुनरपि च जगद्यौवनं सद्य उद्यन् उद्योतोद्योति तद्यौर्द्यतु दिवसकृतो सावद्यानिवोद्य आवानैश्चन्द्रकान्तैश्च्युततिमिरतया तानवात्तारकाणाम् एणाङ्कालोकलोपात् उपहतमहसामोषधीनां लयेन आरादुत्प्रेक्ष्यमाणा क्षणमुदयतटान्तर्हितस्या हिमांशोः आभाप्राभातिकीवोऽवतु न तु नितरां तावदाविर्भवन्ति सानौ सानौदयेनारुणितदलपुनर्यौवनानां वनानाम् आलीमालीढपूर्वा परिहृतकुहरोपान्तनिम्नातनिम्ना भावो भावोपशान्तिं दिशतु दिनपतेर्भासमाना समाना राजी राजीवरेणोः समसमयमुदेतीव यस्या वयस्या उज्जृम्भाम्भोरुहाणां प्रभवति पयसां याश्रियेनोष्णतायै पुष्णात्यालोकमात्रं न तु दिशति दृशां दृश्यमानाविधातम् पूर्वाद्रेरेव पूर्वं दिवमनु च पुनः पावनी दिङ्मुखानाम् एनां स्यैनी विभासौ नुदतु नुतिपदैकास्पदं प्राक्तनीवः वाचां वाचस्पतेरप्यचलभिदुचिताचार्यकाणां प्रपञ्चैः वैरञ्चानां तथोच्चारितचतुररुचां चाननानां चतुर्णाम् उच्येतार्चासु वाच्यच्युतिशुचिचरितं यस्य नोच्चैर्विविच्य प्राच्यं वर्चश्च कासच्चिरमुपचिनुता तस्य चण्डार्चिषो वहाम्।